श्रीगुरुभ्यो नमः। गोवर्धनाष्टकम्। गुणातीतपरं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम्। गोलोकाधिपतिं कृष्णविग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम्। नानाजन्मकृतं पापं दहेत्तूलं हुताशनः कृष्णभक्तिप्रदं शश्वद्वन्दे गोवर्धनं गिरिम्। सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम्। सुरूपं स्वस्तिकासीनं सुनासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम्। विश्वरूपं प्रजाधीशं वल्लवीवल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम्। आनन्दकृत्सुराशीषकृतसम्भारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिम्। कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षाद्वन्दे गोवर्धनं गिरिम्। गोवर्धनाष्टकमिदं यः पठेद्भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरा। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्. నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి.